हरिः ओम्। श्रीमान् वेङ्कटनाथार्य कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। ईशानां यगदोष्य वेङ्कटपदे विष्णोर्परप्रेयसी द्वत्वक्षस्थलनित्यवासरसिगां दक्षान्तिसंवर्त्विदीं भस्मालङ्कृतपाणिपल्लवयुतां भस्मासनस्तां श्रियं वात्सल्यादिघ्नोज्ज्वलां भगवतीं वन्दे जगन्मातरम्। मानादीतप्रतितविभवां मङ्गलं मङ्गलानां वक्षपीडं मधुविजयिनो भूषयन्ते स्वकान्त्या प्रत्यक्षानुश्रविकमहिमप्रार्थनीनां प्रजानां श्रेयो मूर्तिं शिवशरणद्वां शरण्यां प्रपद्ये। आविर्भावकलशजलतावत्वरे वापि यस्याः स्थानं यस्य सरसिजवनं विष्णुवक्षस्थलं वा भूमा यस्या भुवनपुकिलं देवि दिव्यं पथं वा सोऽहप्रञ्जैरनवधिगुणा स्तूयसे स्वाकदं त्वं स्तोतव्यत्वं दिशति भवति देहिभिः स्तूयमाना तामेव त्वामनितरस्तोतुमा शंसमानाः सिद्धारम्भः सकलभुवनश्लाघनीयो भवेयं सेवापेक्षा तव चरणयो श्रेयसे यस्य न स्यात्।